ॐ श्री अङ्गारकस्तोत्रम्। अङ्गारकशक्तिधरो लोहिताङ्गो धरासुतः कुमारो मङ्गलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृद्रोगनाशनः विद्युत्प्रभो वृणकरः कामदो धनरत्कुजः सामगानप्रियो रक्तवस्त्रो रक्तायते क्षणः लोहितो रक्तवर्णश्च सर्वकर्मावबोधकः रक्तमाल्यधरो हेमकुण्डली ग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः। ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमां वंशोद्योतकरं पुत्रं लभते नात्र संशयः। योर्जयेदह्नि भौमस्य मङ्गलं बहुपुष्पकैः सर्वा नश्यति पीडा च तस्य ग्रहकृता ध्रुवम्। इति श्रीस्कन्दपुराणे अङ्गारकस्तोत्रं सम्पूर्णम्।